व्यवस्थानिर्वहणकौशलम्। रमापतिः रामनाथपुरस्य प्रसिद्धः वणिक्। प्रभूता सम्पत्तिः सम्पादिता आसीत् तेन। तथापि काचित् अनिज्ञातचिन्ता तं सदा बाधते स्म। वैद्यानां द्वारा तेन चिकित्सा कारिता, बहूनां मार्गदर्शनं प्राप्तं, तथापि तदीयः रोगः तु न उपशान्तः। कदाचित् कश्चन सन्न्यासी तस्य गृहम् आगतः। रामापतेः सेवया सन्तुष्टः सः आशीर्वादपुरस्सारम् उक्तवान्, भवान् नितरां सज्जनः, कार्यं श्रद्धया निष्ठया च क्रियते भवता। परमात्मा भवन्तम् अनन्तसुखेन अनुगृह्णातु इति। सुखं मम ललाटे लिखितं नास्ति इति भाति। अहं कार्ये सदा अवधानवान् भवामि, तथापि न जाने केभ्यश्चित् मासेभ्यः मम मनः किमर्थम् अशान्तं तिष्ठति इति। बहुधा चिन्तनेनापि एतस्य कारणं मया न ज्ञातम् इति उक्तवान् रमापतिः। रमापतेः खेदं ज्ञात्वा सन्न्यासी आश्चर्यचकितः। खेदकारणं ज्ञातुं सः रमापतिं विविधान् प्रश्नान् पृष्टवान्। रमापतेः उत्तराणां श्रवणतः ज्ञातं यत् तदीयं पारिवारिकसुखम् उत्तमम् एव अस्ति, असन्तोषकलहादिकं किमपि तत्र नास्ति इति। अतः सः किञ्चित् विचिन्त्य अपृच्छत्, एतस्मात् नगरात् अन्यत्र किं भवतः कापि सम्पत्तिः अस्ति इति। आम् महास्वामिन्, 5 ग्रामेषु मम कृषिभूमयः सन्ति। तत्रत्याः कृषिकाः एव तासां निर्वहणव्यवस्थां सम्यक् निर्वहन्ति। प्रातिवार्षिकदेयम् अपि विना लोपम् आनीय मह्यं यच्छन्ति इति अवदत् रमापतिः। एतासां कृषिभूमीनां कारणतः यत्र क्वापि असन्तोषः किं कोऽपि जातः स्मृत्वा वदतु इति अवदत् सन्न्यासी। किञ्चित् कालं विचिन्त्य अवदत् रमापतिः, विदुरपुरे मम पितृव्यः एकं राममन्दिरं निर्मापितवान् आसीत्। तस्य व्यवस्था निर्वहणार्थं विशाला भूमिः दानरूपेण दत्ता तेन। तस्मिन् मन्दिरे प्रतिवर्षं रामोत्सवः भव्यरूपेण प्रचलति स्म पूर्वं, किन्तु सा भव्यता इदानीं नष्टा। ततः मम खेदः जातः इति तु सत्यम्। तथापि सः मम अशान्तेः कारणं तु न, यतः तत्रत्यं फलाफलं रामाय एव अर्पितं मया इति। तत् श्रुत्वा सन्न्यासी हसन् अवदत्, फलाफलं भगवते अर्पितम् इति भावितं चेत् कर्तव्यं न समाप्यते खलु। भवान् तु मन्दिरे स्थितायाः अव्यवस्थायाः समीकरणभारं भगवती आरोपितवान्। एतत् एव भवतः अशान्तेः मूलकारणम् इति। तथा न स्यात् इति मम भाति। गते वर्षे अहं स्वपत्नीकः गत्वा तत्रत्यां परिस्थितिं परिशील्य आगतवान्। सर्वम् अपि सम्यक् एव अस्ति इति मम अभासत। लोपः कस्मिन् अंशे इति मया न अवगतम्। अतः मया मौनम् आश्रितम् इति अवदत् रमापतिः। पूर्वजयेषु यादृशी रामभक्तिः आसीत् तादृशी भवती न दृश्यते। अतः एव भवान् लोपस्य कारणम् अज्ञात्वा एव प्रत्यागतः। यावत् तत्र रामोत्सवः सवैभवं न प्रचलिष्यति, तावत् भवतः मनसः अशान्तिः न अपगमिष्यति इति अवदत् सन्न्यासी। रामोत्सवः सवैभवं प्रचलेत् इति तु अन्यः विषयः।
तस्य मम मनसः अशान्तेः च सम्बन्धं किमपि अहम् इतोपि न पश्यामि इति स्वस्य आशयं विशीदीकृतवान् रमापतिः। तदा सन्न्यासी मन्दहासपूर्वकम् अवदत्, वत्स, मन्दिरस्य निर्माणं यज्ञसमम्। मन्दिरे भगवतः उपस्थितिः विशेषतः भवति। मन्दिरव्यवस्थायाः कारणतः तत्र उद्योगे नियुक्तानां जीविकापि प्रचलति। एतस्यां व्यवस्थायां लोपः कोऽपि यथा न भवेत् तथा करणं भवतः कर्तव्यम्। एतत् कर्तव्यं सम्यक् करणीयम् इति भवतः मनः इच्छति, किन्तु तत् कृतं न भवति। अतः पुनरपि तत्र गत्वा व्यवस्थाभागः सुसूक्ष्मं परिशीलनीयः भवता। योग्याः जनाः व्यवस्थायां नियोजनीयाः। तत्रत्या व्यवस्था दोषरहिता भवति चेत् एव भवतः शान्तिः अपगच्छेत् इति अवदत् सन्न्यासी। मन्दिरस्य व्यवस्था उत्तमजनानाम् आधीन्ये एव अस्ति इति मम दृढः विश्वासः अस्ति। एवं स्थिते अपि कोऽपि लोपः कथमपि जायमानः अस्ति इति तु आश्चर्याय इति वदन् रमापतिः तत्रत्यां व्यवस्थां विवृतवान्। तत्र चत्वारः अर्चकाः सन्ति। रामं सीताम् आञ्जनेयं च तेषु एकैकः पूजयति। चतुर्थः वेदपारायणं करोति निरन्तरम्। श्रीरामसङ्कीर्तनार्थं चत्वारः सङ्गीतज्ञाः नियुक्ताः सन्ति। पुराणप्रवचनादिनिमित्तम् एकः कथावाचकः अस्ति। कृष्यादिकार्यर्थं दश कृषिकाः सन्ति। आयव्ययादिगणनां द्रष्टुं द्वौ लिपिकारौ स्तः। एतां समग्रां व्यवस्थां गतवर्षपर्यन्तं राजशेखरः नाम कश्चन वृद्धः परिशीलयति स्म। तस्य परिवारजनः कोऽपि न आसीत् इत्यतः अहोरात्रं सः मन्दिरे एव निवसति स्म। तस्य दिवङ्गतेः अनन्तरम् उद्दालकाचार्यनामकः कश्चित् तां व्यवस्थां निर्वहति। एते सर्वे स्वकार्ये समर्थाः विश्वासार्हाः च इति। उद्दालकाचार्यस्य नियुक्तेः अनन्तरम् एव तत्र व्यवस्थायां शैथिल्यम् आगतं स्यात् ननु इति अपृच्छत् सन्न्यासी। उद्दालकाचार्यः असमर्थः अविश्वासार्हः वा न, सर्वतोमुखसामर्थ्यं तस्य। आवश्यकतायां सत्यां सः पाकम् अपि करोति। सम्मार्जनम् अपि नास्ति सङ्कोचः तस्य। मन्दिरस्य स्वच्छतां सर्वदा रक्षति सः। शास्त्रसाहित्यादिषु तस्य ज्ञानम् उत्तमम् अस्ति। सङ्गीतज्ञानं वहन् सः वेदज्ञः अपि। गणनाव्यवहारे अपि तस्य नैपुण्यम् अस्ति। विश्वासार्हता तु प्रश्नातीतः। तादृशः समर्थः अन्यः कोऽपि न लभ्यते इति विदुरपुरीयाः सर्वे तस्य प्रशंसां कुर्वन्ति। एतस्य तात्पर्यं सिद्धं यत् सः राजशेखरात् अपि श्रेष्ठः इति इति अवदत् रमापतिः। न तथा। राजशेखरवर्यस्य जीवने रामात् अन्यः कोऽपि विषयः न प्रविशति स्म। भवतः कथनं वस्तुस्थितितः भिन्नम् अस्ति इति भाति मम। तत्र गत्वा स्थितिः दृष्ट्वा चेदेव समस्यायाः मूलम् अवगतं भवेत्। अतः आवां विदुरपुरं गच्छाव। समस्यानिवारणार्थम् अहं यथाशक्ति साहाय्यं करिष्यामि इति उक्तवान् सन्न्यासी। ततः उभौ अपि विदुरपुरं गतवन्तौ। तत्र सर्वस्य परिशीलनात् स्पष्टम् अभवत् यत् उद्दालकाचार्यः सुयोग्यः एव इति। तदा तस्य विषये अन्यत् अपि ज्ञातं यत् पत्न्याः विषये विशेषा प्रीतिमान् सः पत्न्या सूचितेषु कार्येषु एव अधिकव्यापृतः भवति इति।
तस्य पत्नी सुशीला उत्तमा महिला एव। रामे विशेषभक्तिः अपि अस्ति तस्याः। परोपकारे अपि आसक्तिः तस्याः। भक्तगणे मम अभिज्ञानं विशेषतः स्यात् इति तस्याः प्रबला इच्छा। अतः सा सङ्कीर्तनम्, अन्नदानं, वस्त्रदानम् इत्यादीन् कार्यक्रमान् प्रतिदिनम् अपि व्यवस्थापयितुम् इच्छति। किन्तु सा एकाकिनी तत्सर्वं निर्वोढुं न शक्नोति। अतः पतिं साहाय्यं याचते। तस्याः कार्यक्रमाणां व्यवस्थापने व्यग्रः उद्दालकाचार्यः क्वचित् मन्दिरकार्याणि समये निर्वर्तयितुं न शक्नोति। क्वचित् सा मन्दिरस्य उद्योगिनः अपि स्वकार्ये योजयति। एतस्य सर्वस्य परिणामतः मन्दिरव्यवस्थायां शैथिल्यं दृश्यते। एतत् सर्वं ज्ञात्वा सन्न्यासी रमापतिम् अवदत्, लोपः कुत्र इति तु स्पष्टम्। अतः रमापतेः स्थाने तदीया पत्नी सुशीला एव नियोज्यते चेत् समस्या परिहृता भविष्यति इति। किन्तु मन्दिरव्यवस्थानिर्वहणे तस्याः कौशलम्, अनुभवः वा सर्वथा नास्ति खलु इति अवदत् रमापतिः। किं तेन? यद्यपि तस्याः तादृशं सामर्थ्यं नास्ति, तथापि सा सामर्थ्यवतः द्वारा कार्यसम्पादनकलां जानाति। गौरवप्राप्तीच्छा तस्याः प्रबला अस्ति। व्यवस्थापकपदे नियोजनेन तस्याः सा अपेक्षा पूर्णा भवति। ततः तृप्ता सा उद्दालकाचार्यद्वारा कार्याणि कारयिष्यति। उद्दालकाचार्यः तु पदाभावे सत्यपि पत्नीप्रेम्णा कार्यं कुर्यात् एव। अतः समस्या निश्चयेन परिहृता भविष्यति इति सविश्वासम् अवदत् सन्न्यासी। सन्न्यासिना यथा सूचितं तथैव कृतवान् रमापतिः। ततः अल्पे एव काले राममन्दिरे पूर्वतनं वैभवं दृष्टिगोचरं जातम्। सर्वे सुशीलायाः सामर्थ्यं प्रशंसन्ति स्म इत्यतः सुशीला तृप्ता जाता। पत्न्या सूचितस्य कार्यस्य करणात् एव स्वस्य सार्थक्यं भावयन् उद्दालकाचार्यः अपि मन्दिरकार्ये आत्मानं पूर्णतः नियोजितवान्। कथा समाप्ता।